श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। 15th पद्धति रत्नसामान्यपद्धति पञ्चदशी। उदर्चेशस्ते रङ्गेन्द्र पादावणी बहिर्मणीन् अन्तर्मणिरवं श्रुत्वा मन्ये रोमाञ्चिताकृतीन् विदेहि शौरेर्मणिपादुके त्वं विपद्यमाने मणिरश्मिजालै आसीदतामन्तककिङ्कराणां वित्रासनान् वेत्र लताविशेषान् मुकुन्दपादावनिमध्यनाढ्या मूर्धन्यया निष्पततो मुमुक्षो ब्रह्मलोकादवलम्बनार्थं रत्नानि ते रश्मिगणं सृजन्ति असूर्यभेद्यां रजनीं प्रजानाम् आलोकमात्रेण निवारयन्ति। आमोघवृत्तिर्मणिपादरक्षे मुरद्विषो मूर्तिमती दया त्वं रङ्गेशपादावनितावकानां रत्नोपलानां द्युतयः स्फुरन्ति श्रेयःफलानां श्रुतिवल्लरीणाम् उपघ्नशाखा इव निर्व्यपाया कस्यापि पुंसः कनकापगायाः पुण्ये सलीलं पुलिने शयालोः समीपवृत्तिर्मणिपादुके त्वं संवाहयन्तीव पदं करैः स्वैः। दिदृक्षमाणस्य परं निधानं स्नेहान्विते योगदशाविशेषे संवित्प्रदीपं मणिपादरक्षे सन्दुक्षयन्तीव मरीचयस्ते। समाधिभाजां तनुते त्वदीया रङ्गेशपादावनिरत्नपङ्क्ति स्थानं प्रयातुं तमसम्पत्परं तत् प्रदीपकृत्यं प्रभया महत्या विद्नासि रङ्गेश्वरपादरक्षे मन्ये यथार्हं मणिरश्मिजालै सेवानतानां त्रिदशेश्वराणां शेषापटिं शेखरसन्निकृष्टां भजन्ति रङ्गेश्वरपादरक्षे प्रकल्पयन्तो विविधान् पुमर्थान् उदर्चिषश्चिन्तयतां जनानां चिन्तामणित्वं मनयस्त्वदीयाः। न तस्य दत्ते नदराजकन्या पातुं शुभान् पादनकेन्दुरश्मीन् मणिप्रभाभिप्रतिपन्नपक्षां लीलाचकोरीमिव पादुके त्वां जनस्य रङ्गेश्वरपादुके त्वं जातानुकम्पा जनयस्य यत्नात् आकृष्य दूरान्मणिरश्मिजालैरनन्यलक्ष्याणि विलोचनानि रङ्गेशपादावनितावकीनै स्पृष्टा कदाचिन्मणिरश्मिपाशै कालस्य घोरं न भजन्ति भूयः कारागृहान्तेषु कशाभिघातं रत्नानि रङ्गेश्वरपादरक्षे त्वदाश्रितान्यप्रतिघैर्मयूखैः आसेदुषीणां श्रुतिसुन्दरीणां वितन्वते वर्णनिचोललक्ष्मीं निद्रारसप्रणयिनो मणिपादरक्षे रङ्गेश्वरस्य सविदं प्रतिपद्यमाना शय्यापनीन्द्रमभितो भवती विधत्ते रत्नांशुभिर्यवनिकामिव दर्शनीयां। सद्यस्वदुग्रहदशानमिताकृतीनां स्रस्तां शुकं निचरुचा मणिपादुके त्वं पद्मासहायपरिवारविलासिनीनां पट्टांशुकैरिव पतोधरमावृणोषि देवस्य रङ्गवसते पुरतः प्रवृत्तैरुद्धूतविश्वतिमिरामणिरश्मिजालै मन्ये मदीयहृदयायतनप्रवेश माङ्गल्यदीपकणिकां मणिपादुके त्वाम् आकीर्णरत्नकिरणां मणिपादुके त्वां रङ्गेश्वरस्य ललितां विपिनं प्रतीम यत्संश्रयेण भवति स्थिरभक्तिमूल्यं कैवल्यमत्र जगतां क्रयविक्रयार्हम् व्यक्तुं शमं भगवतो जगदीश्वरत्वं वज्राङ्कुशध्वजसरोरुहचक्रचिह्नम् आश्लिष्य निर्भररुचिं मणिपादुके त्वाम् आसीदनाभरणसुन्दरमङ्घ्रिपद्मं रत्नप्रभापटलचक्रमनोहरा त्वं पद्मारुणं पदमिदं त्वयि रङ्गभर्तुः मन्ये तदेतदुभयं मणिपादरक्षे चक्राब्जमण्डलमकिञ्चन रक्षणार्हम्। त्रासात् स्वयं प्रणमतां धनुजेश्वराणां सङ्केवलूनः शिरसामपि मौलिरत्नैः आयोजयत्यनुकलं मणिपादुके त्वां सैरन्ध्रिकेव मुरवैरिकृपाणधारा आस्कन्दनानि विबुधेन्द्रशिखामणीनां त्वामाश्रितान्यसुरसूदनपादरक्षे रत्नानि ते स्तुतिसुवर्णपरीक्षणार्थे नूनं भजन्ति निकषोपलतां कवीनां पादावणिप्रणयिनां प्रतिपादितार्तां क्रीडासरोजमिव शौरिपदं वहन्ति प्रत्युक्तरत्ननिकरप्रतिपन्नशोभां पश्यामि रोहणगिरेरदिदेवता त्वम्। यामेव रत्नकिरणैर्मणिपादरक्षे चूडापदे तनुभृतां भवती विधत्ते शक्रादिदैवतशिखामणिराज्यमानैः तामेव ते प्रकटयन्ति पदैरभेक्यां रत्नाङ्कुरैरविरला मणिपादरक्षे पाकोन्मुखैः परिगता पुरुषार्थसस्यै देवेन रङ्गपतिना जगतां विभूत्यै केदारिकेव कृपया परिकल्पिता त्वं निर्दूतमोहतिमिरास्तव रत्नदीपैः निर्विश्य मानविभवं नदराजपुत्र्या प्रत्यक्षयन्ति निगमान्तनिगूढमत्तं पादावनि त्वयि निवेशिषत भावबन्धाः। रत्नोपलप्रकरसम्भव एष दूरात् रङ्गादिराजचरणावनितावकीनः आर्द्रापराधपरिखिन्नधियां प्रजानाम् आश्वासनार्थ इव भाति करप्रसार व्यामुह्यतो विषयि बालमृगान्मदीयान् संसारघर्मजनितासु मरीचिकासु। बाधावनि प्रगुणरत्नमयूखजालैर् आकृष्यभीष्टमय केशवकान्तिसिन्धौ अन्तर्निधाय मुनिभिः परीक्ष्यमाणा मात्मीयरश्मि गुणितां मणिपादरक्षे रङ्गेशपादकमलप्रतिपन्नमुद्रां नीवीमवैकि भवतीं निगमान्तवाचां रामस्य रङ्गवसते शरणानुषङ्गात् काष्ठां गतां भुवनपावनतां ददाना पादावनी प्रचुररत्नशिलानिबद्ध संसारसन्तरणसेतुरसि प्रजानां दिवि षण्मुकुटेषु सञ्चरन्त्याः प्रचुरस्ते मणिपादुके प्रकाश दिवि रङ्गपतेर्महोत्सवार्थं विदता वन्दमालिकेव भाति प्रभवन्ति दवीयसां स्वभावात् तव रत्नानि मुकुन्दपादरक्षे अयसामिव हन्त लोहकान्ता कठिनानां मनसां विशर्कणाय परिपश्यति देवि रङ्गनाथे रहसि त्वं सविधे निविश्य लक्ष्म्या परिपुष्यसि रत्नदामभिः रणसूयेव मनोज्ञमङ्गरागं तव रत्नकरार्पितं नवीनं परिगृह्य स्थिरमंशुकं मनोज्ञं जरदं शुकवत् सुखेन देहं कृतिनः केशवपादुके त्यजन्ति अभितो मणिपादुके निबद्धै कृतसंस्कारविशेषमात्मरत्नै कुरुते भवती पदं मुरारे कठिनेऽस्मिन् हृदि मे निवेशयोग्याम् निजरत्नकराञ्जलैर्मदीयान् अपराधानवधूय दत्तसाम्या रमया सहितस्य रङ्गभर्तो पदयोरर्पय पादुके स्वयं मां रश्मिजालपरिवेशबन्धुरा रङ्गभूमिपतिरत्नपादुके विश्वलोचनविहङ्गहारिणि वागुरेव वितता विराजसे। मानसाम्बुजविकासहेतुभिः सेविता मणिगणैः प्रभाकरैः पादुके वहसि सद्भिराश्रितां देवि विष्णुपदसम्पदं नवाम् अधिशयितपणीश्वरस्य शौरे स्वयमधिरूढपदोपधानपार्श्व मणिवलयजुषाकरेण मन्दं स्पृशसि पदावनि पादयोर्युगं तन् भवत्यन्ते त्वां प्रणतस्य जन्तो तदोकोऽग्रज्वलनं त्वत्प्रकाशै यतो नाड्यामध्यमया विनिर्यन् गतिं विन्धेत् केशवपादरक्षे अशिथिलपरिणद्ध रश्मिजालैर्मणीनां दुरधिगमतमं नः पारमारोपयन्ति कमलनयनमाद्यं कर्णधारं ददाना भवसि भवपयोधे पादुके पोतपात्रे मणिगणकिरणैस्ते कल्पिते गुल्मभेदे मृगयुरिव कुरङ्गी त्वां पुरस्कृत्य भव्यां हरति चरणरक्षे भक्तिपाशावरुद्धं हृदयहरिणयूथं। प्राणिनां रङ्गनाथ परिचितपदमूला पादुके रङ्गिनस्त्वं प्रभवति भुजमध्ये कौस्तुभोऽयं तथापि भवति वृषमदस्तात् तेजसाद्भव्यभूम्ना शलभितदुरितानां तावकानामणीनां कल्पश्रेणीदिनपरिणतौ जन्तुजाले प्रसुप्ते विश्वव्याप्ते जगति तमसा पादुके तादृशेन स्त्यानालोकैस्तव मणिगणैर्वासगेहप्रदीपा सम्पद्यन्ते इह कमलया जागरूकस्य यूनः। श्रीरङ्गेन्दोश्चरणकमल द्वन्द्वसेवावलेपात् आरूढायां त्वयिमकभुजा मानतान्मौलिबाघान् तेषां चूडामणिभिरनघै स्तावकानां मणीनां केशाकेशी प्रभवति मितस्त्रासलेशोज्जितानां त्वद्रत्नोपलरश्मिपञ्जरतनोत्राणं स्थिरं बिभ्रत मातर्माधव पादुके न तु पुनर्हस्तैः स्पृशन्त्याकुलैः दूरोऽसिक्ता दुरढ्यजिह्म गभिलद्वा पालकोपानलज्वालामित्रकठोरवेत्रलतिका दत्तार्द्रचन्द्रं वपो संवर्तोदितसूर्यकोटिसदृशे रङ्गेशपादावणी प्रस्तौषि प्रतियत्नरत्ननिकर ज्योतिश्चटामुद्भटां तन्मन्ये तदनन्यसूरिपरिषन् मध्ये निवेशायन तादृग्वासरसेऽपि भेक्तुमचिरा दस्माकमन्दं तमः सलीलं विनयस्य त्वयि चरणरक्षे निजपदं यदृच्छा निष्क्रान्ते विहरति हरौ रङ्गरसिके दिशासौधानष्टौ जनयसि तदा निर्भरमिलन् अनिच्छाया माया घनघटितकेतो व्यतिकराण महार्घेराश्लिष्टं मणिभिरवधो वधूतद्युमणिभिः कथञ्चेक्षेत्रज्ञैरधिगतपदामम्ब भवतीं मुकुन्देन त्रातुं पदकमलमूले निनिहितां निराबाधां मन्ये निधिमनघवाचां निरवधिं तापत्रयं निरुन्दे पचति कषायान् विशोषयति पङ्कं तेजस्त्रितयमिदं ते शङ्के रङ्गेन्द्रपादुके तेजः। इति श्रीपादुकासहस्रे रत्नसामान्यपद्धतिपञ्चदशी। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।